पूर्वेऽपि कर्दमपराशरपाण्डुमुख्याः यत्सेवया गुणगणाढ्यमपत्यमापुः तं पूर्णसद्गुणतनुं करुणामृताब्धिं नारायणं कुलपतिं शरणं व्रजेम। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। व्यासाय भवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। प्रथमो हनुमन्नाम द्वितीयो भीम एव च पूर्णप्रज्ञः तृतीयस्तु भगवत्कार्यसाधकः। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वञ्च हनुमस्मरणात् भवेत्। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। श्रीगुरुभ्यो नमः। अस्मिन् श्रीमद्भगवद्गीता उत्सव समारोप समारंभे विविध भाषाजनाः सम्मिलिताः। कर्नाटकदेशे कन्नडभाषा, आन्ध्रदेशे तेलुगुभाषा एवं इस्कान् प्रदेशेषु आङ्ग्लभाषा इति बहुभाषा सम्मेलनं गीतोत्सवमध्ये सञ्जातम्। अतः मातृभाषायां किञ्चित् वदामि। सर्वभाषाणां मूलं संस्कृतं। कन्नडभाषायाः, तेलुगुभाषायाः, आङ्ग्लभाषायाः सर्वभाषाणां जननी संस्कृतम्। अतः संस्कृतभाषा सर्वसम्मतभाषा। विश्वभाषा। सर्वाः भाषाः संस्कृतभाषया सञ्जाताः। न केवलं भारतीयभाषा परन्तु आङ्ग्लभाषा अपि संस्कृतभाषया सञ्जाता। संस्कृतभाषायाः पिता आङ्ग्लभाषायां फादर्, संस्कृतभाषायाः माता आङ्ग्लभाषायां मदर्, संस्कृतभाषायाः भ्राता आङ्ग्लभाषायां ब्रदर्, संस्कृतभाषायाः स्वसा आङ्ग्लभाषायां सिस्टर्, संस्कृतभाषायाः सूनुः आङ्ग्लभाषायां सन्। पिता फादर्, माता मदर्, भ्राता ब्रदर्, स्वसा सिस्टर्, सूनु सन्। एवं संस्कृतभाषा विश्वभाषा, सर्वभाषाणां मूलम्। अन्याः भाषाः प्रादेशिकभाषाः। कन्नडभाषा, तेलुगुभाषा राज्यभाषा वर्तते। हिन्दीभाषा राष्ट्रभाषा। आङ्ग्लभाषा अन्ताराष्ट्रीयभाषा। परन्तु संस्कृतभाषा अन्तर्लोकीयभाषा। परलोके अपि संस्कृतभाषा वर्तते। स्वर्गलोके अपि संस्कृतभाषा देवभाषा वर्तते। अतः संस्कृतभाषा विश्वभाषा, पवित्रभाषा, वेदभाषा, गीताभाषा। भगवद्गीता संस्कृतभाषायां वर्तते। वस्तुतः श्रीकृष्णः अर्जुनः हिन्दीवाला, हिन्दीभाषा उत्तरभारते वर्तते। परन्तु भगवद्गीता उपदेशः संस्कृतभाषायां वर्तते। भगवद्गीता भगवान् ने कहा इति नास्ति, अर्जुन ने कहा इति नास्ति। भगवान् उवाच अर्जुन उवाच इति संस्कृतभाषायां भगवद्गीता वर्तते। अतः संस्कृतभाषा पवित्रभाषा, श्रेष्ठभाषा, पावनभाषा। अतः संस्कृतभाषायां
ಗೀತೋತ್ಸವ ಸಮಾರೋಪ ಸಮಾರಂಭ ವಿಷಯೇ ಕಿಂಚಿತ್ ವದಾಮಃ. ಅಸ್ಮಿನ್ ದಿವಸೆ ಗೀತೋತ್ಸವ ಏಕಮಾಸಪರ್ಯಂತಂ ಬೃಹತ್ ಗೀತೋತ್ಸವಃ ಗೀತಾಚಾರ್ಯ ಸನ್ನಿಧೌ ಪ್ರವೃತ್ತಃ. ಏಕಮಾಸಪರ್ಯಂತಂ ಭಗವದ್ಗೀತಾ ವಿಷये ಅನೇಕೆ ಕಾರ್ಯಕ್ರಮಾः ಸಂಜಾತಾः. ಸಮಗ್ರ ಪರ್ಯಾಯः ವಿಶ್ವಗೀತಾ ಪರ್ಯಾಯ ಇತಿ ಭಗವದ್ಗೀತಾ ಪ್ರಚಾರಾರ್ಥಂ ಪರ್ಯಾಯः ಸಂಕಲ್ಪಿತಃ. ಅತಃ ತಾದೃಶ ವಿಶ್ವಗೀತಾ ಪರ್ಯಾಯ ಕೋಟಿಗೀತಾಲೇಖನಯಜ್ಞ ಇತಿ ಏಕಕೋಟಿಜನೈः ಭಗವದ್ಗೀತಾಲೇಖನಯಜ್ಞः ಸಮರ್ಪಿತಃ ವರ್ತತೆ. ಲಕ್ಷಕಂಠಗೀತಾ ಇತಿ ಏಕಲಕ್ಷಜನೈः ಭಗವದ್ಗೀತಾ ಪಠನಂಚ ಕೃತಂ ವರ್ತತೆ. ಅಸ್ಮಾಕಂ ದೇಶಸ್ಯ ಪ್ರಧಾನಿ ಶ್ರೀ ನರೇಂದ್ರ ಮೋದಿ ಮಹೋದಯಃ ಲಕ್ಷಕಂಠಗೀತಾ ಪಾರಾಯಣೆ ಭಾಗಂ ಸ್ವೀಕೃತವಾನ್. ಅತಃ ವಿಶ್ವಗೀತಾ ಪ್ರಚಾರಃ ವಿಶ್ವಗೀತಾ ಪರ್ಯಾಯಂ ಸಂಕಲ್ಪಿತಃ ಪರ್ಯಾಯೇ ಸಂಕಲ್ಪಿತಃ ಸಂಪೂರ್ಣಃ ಇತಿ ಅಸ್ಮಾಕಂ ಆಶಯಃ. ಅಸ್ಮಿನ್ ಸಮಾರೋಪ ಸಮಾರಂಭೆ ಪವನಕಲ್ಯಾಣ ಮಹೋದಯಃ ಆಗತ್ಯ ಕಲ್ಯಾಣೋತ್ಸವಂ ಕರೋತಿ. ಅತಃ ಕಲ್ಯಾಣೋತ್ಸವಃ ಮಂಗಳೋತ್ಸವಃ. ಮಂಗಳೋತ್ಸವಾರ್ಥಂ ಕಲ್ಯಾಣಪುರುಷಃ ಆಂಧ್ರಪ್ರದೇಶಾತ್ ಆಗತಃ ಇತಿ ಅಯಂ ಗೀತೋತ್ಸವಃ ಅತ್ಯಂತಂ ಸಂಪೂರ್ಣಃ ಅರ್ಥಪೂರ್ಣಃ ಇತಿ ವಯಂ ಭಾವಯಾಮಃ. ಅಸ್ಮಾಕಂ ಶ್ರೀಕೃಷ್ಣಃ ಪವನಪ್ರತಿಷ್ಠಿತಃ ಕೃಷ್ಣಃ. ಶ್ರೀಮಧ್ವಾಚಾರ್ಯಾः ವಾಯು ಅವತಾರಾः. ಶ್ರೀಮಧ್ವಾಚಾರ್ಯಾः ವಾಯು ಅವತಾರरूपेण तृतीय अवताररूपेण भूमौ आगत्य द्वारकातः श्रीकृष्णं स्वीकृत्य अत्र प्रतिष्ठां कृतवन्तः. अतः उडुपी श्रीकृष्णः पवनप्रतिष्ठितः श्रीकृष्णः. तादृश पवनप्रतिष्ठित श्रीकृष्ण दर्शनार्थम् अस्माकं गीतोत्सव समारोप समारंभार्थं पवनकल्याण आगमेन अयं विश्वकल्याणम् आसीत् इति वयं भावयामः. श्रीकृष्णः यत्र यत्र भक्तः वर्तते तत्र भक्तम् आकर्षणं कृत्वा अनुग्रहं करोति. कृष्णस्य अर्थ एव आकर्षणम् इति. कर्षति इति कृष्णः. कृष्णः सर्वान् भक्तान् आकर्षति. अतः अस्माकं कृष्णः आन्ध्रप्रदेशस्थ पवनकल्याणस्य आकर्षणं कृत्वा अत्र समाहूय अनुग्रहं कृतवान्. ये ये सनातनधर्मरक्षणार्थं विशेषसेवां कुर्वन्ति श्रीकृष्णः तेषाम् इन्विटेशन् प्रेषयति आगच्छतु इति. अस्माकं नरेन्द्रमोदी महोदयः सनातनधर्मरक्षणार्थं भगवद्गीतारक्षणार्थं विशेषकार्यं करोति. अतः नरेन्द्रमहोदयस्य इन्विटेशन् श्रीकृष्णेन दत्तम्. एवं पवनकल्याणमहोदयश्च सनातनधर्मरक्षणार्थं हिन्दूधर्मरक्षणार्थं विशेषकार्यं विशेषप्रयत्नं करोति. अतः श्रीकृष्णः तस्यापि इन्विटेशनम् आमन्त्रणं दत्तवान्. तम् आहूय विशेष अनुग्रहं कृतवान्. भगवद्गीता उत्सव समारोप समारंभे भगवद्गीता सन्देशः न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति. कृष्णः वदति कल्याणकर्ता सर्वदा वर्धते, तस्य कापि हानिः नास्ति. न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति इति भगवद्गीतायाः सन्देशः. तस्य दृष्टान्तः पवनकल्याणः. सः कल्याणकृत् वर्तते, एवं प्रतिदिनं वर्धते च. तस्य जनप्रियता प्रतिदिनं वर्धते. अतः गीता आशय प्रतिमूर्तिः अस्माकं पवनकल्याणमहोदयः
अत्र आगतः इति महान् सन्तोषः। अस्मिन् सन्दर्भे तिरुपति देवालयस्य प्रतिनिधयः एवं विश्वसंस्था कृष्णसंस्था इस्कान् संस्थायाश्च प्रतिनिधयः आगत्य एतादृश विश्वगीता समारम्भम् अत्यन्तम् अर्थपूर्णं कृतवन्तः। तेषां सर्वेषाम् अभिनन्दनम् अस्मिन् सन्दर्भे वयं कुर्मः। भगवद्गीता सन्देशप्रसारार्थम् अयं कार्यक्रमः सार्थकः इति अस्माकम् आशयः वर्तते। भगवद्गीता यदि किञ्चित् अधीता तेन सर्वमपि ज्ञानं प्राप्तं भवति। श्रीमध्वाचार्याः वदन्ति यदि भगवद्गीता अधीता किमन्यैः शास्त्रविस्तरैः। भगवद्गीता अध्ययनेन सर्वशास्त्र अध्ययनं भवति इति। तादृशगीता उपदेशः अस्मिन् काले अत्यन्तम् आवश्यकः वर्तते। अस्मिन् जगति महती समस्या टेन्शन् समस्या वर्तते। टेन्शन् प्रतिदिनं वर्धते। जनानां मनसि प्रतिदिनं टेन्शन् वर्तते। मोबैल् आगमनार्थं टेन्शन् द्विगुणम् आसीत्, डबल् आसीत्। सर्वजनानां टेन्शन् प्रतिदिनं वर्धते। तस्य सूक्तपरिहारः भगवद्गीता अध्ययनं। यदि भगवद्गीता अध्ययनं भवति टेन्शन् गच्छति। अतः अस्मिन् टेन्शन् युगे भगवद्गीतायाः आवश्यकता अत्यन्तं वर्तते। भगवद्गीता सर्वजनानाम् उपयोगिनी वर्तते। सर्वविश्वस्तजनानां भगवद्गीता अत्यन्तम् आवश्यकी वर्तते। भगवद्गीता न मतीयग्रन्थ, न हिन्दूमतीयग्रन्थ। भगवद्गीता सर्वसन्मतिग्रन्थ, सर्वजनानां सन्मतिं ददाति। अतः तादृश भगवद्गीता प्रचारः अत्यन्तम् आवश्यकः इति कारणेन अस्माकं पर्यायनिमित्तेन गीताप्रचारं बृहद्रूपेण कृतं वर्तते। तादृश प्रचार भगवद्गीता प्रचारसमये एतादृशसमारोपसमारम्भे विश्वप्रतिनिधयः सर्वेपि आगताः। तेषां सर्वेषाम् अपि हार्दम् अभिनन्दनम् अस्मिन् सन्दर्भे अस्माभिः क्रियते। विशेषतः उपमुख्यमन्त्री आन्ध्रप्रदेशस्य उपमुख्यमन्त्री श्रीनिवासस्य प्रतिनिधिरूपेण अत्र आगतः इति अस्माभिः चिन्त्यते। तिरुपति श्रीनिवासः, सः न केवलं श्रीनिवासः परन्तु सः वेङ्कटकृष्णः, कृष्ण एव श्रीनिवासरूपेण तिरुपतिमध्ये वर्तते। तादृश आन्ध्रप्रदेशात् उपमुख्यमन्त्री यथा उपेन्द्रः वर्तते तद्वत् उपमुख्यमन्त्री अत्र आगत्य एतादृशसमारम्भे भागम् ऊढवान्। सः अन्यश्च सः कृष्णदेवराय वंशस्थः। अस्माकं विजयनगर कृष्णदेवराय महाराजा यः आसीत् तस्य वंशस्थः अस्माकं पवनकल्याणमहोदयः। अतः कृष्ण अनुग्रहस्य विशेषभाजनं पात्रम् इति वयं भावयामः। अस्मिन् सन्दर्भे पवनकल्याणमहोदयस्य अभिनवकृष्णदेवराय इति प्रशस्तिं वयं दातुम् उत्सुकाः। यथा कृष्णदेवरायः विजयनगरमध्ये सर्वसनातनधर्मस्य प्रतिष्ठां कृतवान्, व्यासराज अनुग्रहेण कृष्णदेवरायः यथा आदर्शराज्यं कृतवान् तथा अस्माकम् अभिनव कृष्णदेवराय महोदयः पवनकल्याणमहोदयः अस्माकं देशे सनातनधर्मरक्षणार्थं विशेषरूपेण यशस्वी भूयात् इति प्रार्थनां कृत्वा इदानीमेव सः कोटिगीतालेखनयज्ञस्य दीक्षामपि स्वीकृतवान्। सोऽपि भगवद्गीतालेखनयज्ञे पात्रं स्वीकृतवान्। ये भगवद्गीतालेखनयज्ञे पात्रं स्वीकृतवन्तः तेषां मनसः अभीष्टं सर्वदा फलति। अतः पवनकल्याणमहोदयस्यापि मनसः सङ्कल्पः परिपूर्णः भवतु। गीताचार्य
अनुग्रहः विशेषरूपेण भवतु इति आशास्य इदानीं तेषाम् अभिनवकृष्णदेवराय इति प्रशस्तिं वयं श्रीकृष्णानुग्रहरूपेण ददामः।